ॐ देवी शैलपुत्र्यै नमः। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां। पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां। प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगंकुचां। कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कारः पातु वदने लावण्यां महेश्वरी। हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत। फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां। पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां। प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगंकुचां। कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी।
ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कारः पातु वदने लावण्यां महेश्वरी। हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत। फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां। पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां। प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगंकुचां। कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं। धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी। सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी। मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कारः पातु वदने लावण्यां महेश्वरी। हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत। फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां। पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां। प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगंकुचां। कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं। धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी। सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्।
चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगंकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगंकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं
धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां
प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां
शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमं दुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवधरां कान्त कपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृत फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा इति श्री देवी शैलपुत्री स्तोत्र एवं कवचं सम्पूर्णम्।